पुरत्परानन्दरसात्मकेन त्वया भोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुः मदमम्बुजाक्ष निलीयतेसौ मयि मय्यमायं रमापतिः विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष गोविन्द तिरोहितोऽभू राधाभिदां तावत् अजातगरुवाम् अतिप्रियां गोपवधुं मुरारे भवानुपादाय गतो विदूरम् तया सह तिरोहितेत त्वयि जाततापाः समं समेताः कमलायताक्ष वने वने त्वां परिमार्गयन्त विशादमापुः भगवन्नपारम् आचूता चम्पक कर्णिकारा हा मल्लिके मालती बालवल्या किं वीक्षितो नो हृदयैकचोर इत्यादिताः त्वत्प्रवणा विलेपु निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ीक्षकाचित् तापं द्विगुणीचकार त्वदात्मिकाः ताः यमुनातटान्ते तवानुचक्रुः किल चेष्टितानि विचिन्त्य भूयोऽपि तथैव मानात् त्वया वियुक्तां ततसममता समंता विपिने समन्तात तमोवतारवदि मार्गयन्तह पुनर्वमिश्रा यमुना तटान्ते ब्रषं विले पुज्य जगुहु गुणांस्ते तथा व्यथा संकुल मानसानां प्रजांगनानां करुणैक सिंधो जगत्रयी मोहन मोहनात्मा त्वं प्रादुरासी अयि बन्धहासी संदिग्ध संदर्शनम आत्मकांतम त्वावीक्ष्य तन्यः सहसा किं किं न चक्रुः प्रमदातिभारात् सत्वं गदात् पालय मारुतेश नारायण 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 ನಾರಾಯಣ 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 ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು